सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर, दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्कासं हारकुण्डलाभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। विश्वेशं विश्वकर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। फलस्तुति। सूर्याष्टकं पठे नित्यं ग्रहपीडा प्रनाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। आमिषं मधुपानं च यः करोति रवेर्धिने सप्तजन्मा भवेद्रोगी जन्म कर्म दरिद्रता। स्त्रीतैला मधुमांसानि ये त्यजन्ति रवेर्दिने नव्यादिशोकदारिद्र्यं सूर्यलोकं च गच्छति। इति श्री शिवप्रोक्तं श्रीसूर्याष्टकं सम्पूर्णम्। Please like and subscribe to our channel. Don't forget to subscribe. Thanks for watching.